भारतगौरवगाथा। अरण्यतां गतं महद्राज्यम्। भारतीयस्थानानां प्राचीननाम्नां या सूची भवता दत्ता सा चित्ताकर्षिता आसीत्। एषा प्राचीनकाले स्थितानां बहूनां महापुरुषाणां जीवनगतां स्मारयति इति चमेली अवदत्। देवनाथः सन्दीपाभ्यां सह नदीतीरे विहरन्ति। एतेषां नाम्नां कारणतः महापुरुषाणां यथा तथैव महाकार्याणाम् अपि परिचयः प्राप्यते। एवं ननु तात इति अवदत् सन्दीपः। देवनाथवर्यः नदीतीरस्थे आसने उपविश्य दिगन्ते अस्ताचलम् आरोहतः सूर्यस्य सौन्दर्यं निर्निमेषं द्रष्टुम् उद्युक्तः अभवत्। वत्सौ, स्थलनामानि सर्वदा महापुरुषान् एव स्मारयन्ति इति न। लोकोत्तराणां जनानां नारीणां च मनः अवगन्तुं न शक्यते इति किञ्चन वचनं श्रूयते। लोकोत्तराः ऋषयः करुणासागराः, ते तादृशानि अपि कानिचन स्थलनामानि कृतवन्तः यैः सम्बन्धाः जनाः न वीराः न कुलीनाः न वा महापुरुषाः। असामान्यघटनायाः कस्याचित् अङ्गभूताः आसन् ते इत्येकेन एव कारणेन ते स्थलनामसम्बन्धं प्राप्तवन्तः। यदि तादृशानां नाम्नां दीर्घजीवनं न कल्प्येत तर्हि ताः असामान्यघटनाः कालवशात् जनैः विस्मृताः स्युः इति विचिन्त्य तैः तथा कृतं स्यात् इति अवदत् देवनाथवर्यः। यदि तादृश्यः घटनाः विस्मृताः स्युः तर्हि का वा हानिः अभविष्यत्? घटनास्मरणार्थम् अपत्राणां नाम्नाम् अमरत्वकल्पनं दोषाय एव खलु भवेत्? सन्दीपः अवदत्। काश्चन घटनाः तथा महत्पूर्णाः भवन्ति यत् तासां स्मरणम् अत्यावश्यकं भवति। यदा घटनाः स्मार्यन्ते तदा तत्सम्बन्धानि कानिचन अपात्राणि अपि स्मृतिपथम् आगच्छेयुः एव। यदि कृष्णः स्मर्यते तर्हि कंसः अपि स्मृतः स्यात् एव खलु। कृष्णचरित्रतः कंसं वयं पृथक् कर्तुं सर्वथा न शक्नुमः। अतः महापुरुषस्य स्मरणावसरे अल्पयोग्यता कस्यापि स्मरणम् अपरिहार्यं भवति इति अवदत् देवनाथवर्यः। यत्र अल्पयोग्यताकस्य एव प्राधान्यं भवति तादृशी कापि घटना किं प्रवृत्ता इति पृष्टवती चमेली। तादृश्यः घटनाः बहव्यः सन्ति एव। दण्डकारण्यम् एकम् उदाहरणम्। कस्यचन युवराजस्य कारणतः एतत् नाम प्रसिद्धं जातम्। स तु राजा कथमपि योग्यत्वेन परिगणयितुम् अनर्हः आसीत्। देवनाथवर्यः अवदत्। दण्डकारण्यं तदेव खलु यस्य च प्रस्तावः रामायणे दृश्यते। तत् काल्पनिकम् अरण्यं न वा इति पृष्टवती चमेली। तत्काल्पनिकम् इति कथं चिन्तितं भवत्या? इदानीं दण्डकारण्यं यत्र अस्ति तत्र बहुपूर्वम् एकं विशालं नगरम् आसीत्। तस्य स्थलस्य यादृशं वैशिष्ट्यं तादृशं प्रायः अन्यस्य कस्यापि न आसीत्। देवनाथवर्यः अकथयत्। दण्डकारण्यं पौराणिकं खलु, तद् इदानीम् अपि अस्ति इति किं भवतः आशयः? चमेली कुतूहलेन पृष्टवती। वत्से, भारते प्रतिवर्षं 85,350 हेक्टेर् परिमितम् अरण्यं विविधैः कारणैः नाश्यते। एवं स्थिते तत् अरण्यम् इदानीम् अपि अस्ति।
किम् इत्ययम् प्रश्नः कथं वा सुसङ्गतः भवेत्? दण्डकारण्यम् इदानीं नास्यात्, किन्तु स च प्रदेशः तु अस्ति एव। रामायणस्य बह्वीनां घटनानां साक्षिभूतम् अस्ति तत् अरण्यम्। राक्षसी शूर्पणखा अत्रैव रामस्य पुरतः विवाहप्रस्तावम् उपस्थापितवती। ततः कुपितः लक्ष्मणः तस्याः अङ्गच्छेदं कृतवान्। अत्रैव यज्ञादिपवित्रकर्मणः विघ्नम् आचरतः बहून् राक्षसान् संहृतवान् रामः। अत्रैव रावणः सीताम् अपहृतवान्। एतस्मिन् एव अरण्ये रावणस्य सीतापहरणयत्नं विरुध्य युद्धं कृत्वा जटायुः प्राणार्पणं कृतवान्। एतादृशं विशिष्टं वनम् अद्य ओडिस्सा, आन्ध्रप्रदेश, मध्यप्रदेशराज्येषु विभक्तं स्यात् तिष्ठति। तात रामायणघटनाः अस्माभिः श्रुतपूर्वाः, किन्तु दण्डकारण्यस्य कथा अद्यपि न श्रुता एव। तां वदतु कृपया इति सन्दीपः स्मारितवान्। देवनाथवर्यः कथाम् आरब्धवान्। प्राचीने काले दण्डवंशीयाः राजानः विशालं भूभागं परिपालयन्ति स्म। तस्मिन् वंशे दण्डकः नाम कश्चनः राजा आसीत्। विलासप्रियः सः आमोदप्रमोदादिभिः कालं यापयति स्म। कदाचित् सः अश्वम् आरुह्य गच्छन् एकस्य सरोवरस्य समीपे स्थितवान्। स्नानं समाप्य आगच्छन्ती काचित् सुन्दरी तेन दृष्टा। तां दृष्ट्वा दण्डकः अचिन्तयत्, लोके एतादृशी अनुपमसुन्दरी अपि भवितुम् अर्हति किम् इति। अश्वारोहिणं युवकं दृष्ट्वा लज्जिता सा सुन्दरी अन्यां दिशम् अनुसृतवती। दण्डकः अश्वात् अवतीर्य तस्याः अतिसमीपं गतवान्। किं भवान् मार्गभ्रष्टः अस्ति, अथवा किमपि साहाय्यम् अपेक्ष्यते भवता इति पृष्टवती सा तरुणी। तदा दण्डकः अवदत्, अहं यत्र गच्छामि सः एव मार्गः, यतः एतस्य सर्वस्य स्वामी राजा अस्मि। अतः मार्गभ्रष्टतायाः प्रश्नः नास्ति। हाम्, आवश्यकता काचित् तु अस्ति। भवती मह्यम् आवश्यकी। अहं भवतीं परिणेतुम् इच्छामि इति। तदा सा उक्तवती, भवान् आत्मानं राजानं निर्दिष्टवान्, तथापि भवतः राजत्वे मम सन्देहः अस्ति। राज्ञः व्यवहारः राजोचितः एव स्यात् खलु? कापि महिला परिस्थितिद्वये कमपि परिणेतुम् अर्हति। यदि विवाहप्रस्तावः तस्याः सम्मतः स्यात्, यदि वा स च मातापितृभ्याम् उपस्थापितः स्यात्, तर्हि एव सा विवाहम् अङ्गीकर्तुम् अर्हति। भवतः परिणयविषये न अहं सहमता, न वा भवता मम मातापित्रोः अनुमतिः सम्पादिता। अतः आवयोः विवाहः भवितुम् न अर्हति इति। तदा दण्डकः अट्टहासं कृत्वा अवदत्, अये गर्वितबाले, यः कोऽपि कन्यापिता जामातृत्वेन मम प्राप्तिं परमसौभाग्यं भावयेत्। अनुमतिप्राप्त्यादयः शिष्टाचाराः विलम्बकारकाः, अतः तेषां पालने न मम आसक्तिः। भवती मया सह आगच्छतु। राजधानीं प्राप्य मन्त्रिणां द्वारा उपायनैः पूर्णां शकटान् एव सम्प्रेष्य भवत्याः पितरं सन्तुष्टं कारयिष्यामि इति। एतावत् उक्त्वा सः तस्याः हस्तं ग्रहीतुम् उद्युक्तः। सा शुक्राचार्यस्य पुत्री अरजा। ततः अनतिदूरे एव आश्रमः आसीत्। स्थानार्थमेतत्सरः आगतवती आसीत् सा। दण्डकस्य हस्तग्रहणप्रयत्नं निवार्य सा अवदत्, अये परमोद्धत अविवेकिन्, धिक् भवन्तम्।
मम पिता कश्चन महर्षिः। सः भवदीयं समग्रं साम्राज्यम् एव प्राप्य अपि सन्तुष्टः न भवेत्। उत्तमः व्यवहारः एव तं तोषयितुम् अर्हति, न तु धनादिकम्। चरित्रम् एव सर्वश्रेष्ठं मन्यते सः इति। दण्डकः अरजां पुनरपि ग्रहीतुं प्रयत्नं कृतवान्। ततः आत्मनः विमोचनार्थम् अरजा बहुधा प्रयत्नं कृतवती। एतदवसरे तस्याः शरीरे व्रणाः जाताः। अये नीच दुष्ट, शीघ्रम् अपसरतु इतः, अन्यथा उद्दण्डतायाः योग्यं फलं प्राप्यते इति उक्त्वा कथञ्चित् ततः आत्मानं विमोच्य गुल्मानां मध्ये कुत्रापि अदृश्या अभवत् सा। स च प्रदेशः समग्रः तया ज्ञायते स्म एव। तां पुनरपि ग्रहीतुं न शक्तवान् दण्डकः। ततः अनतिदूरे नदीतीरे शुक्राचार्यस्य आश्रमः आसीत्। ध्यानमग्नः शुक्राचार्यः रोदनशब्दं श्रुत्वा नेत्रे उद्घाटितवान्। पुरतः भीता कम्पमाना रुदती पुत्री दृष्ट्वा तेन, वत्से, किं जातम्? किमर्थम् एषा दुर्दशा? इति अपृच्छत् मुनिः। पितुः सान्त्वनं प्राप्य किञ्चित् कालानन्तरं सा प्रवृत्तं समग्रं पितरं निवेदितवती। मुनिः तपोबलेन ज्ञातवान् यत् औद्धत्यव्यवहारं कृतवान् राजा दण्डकः एव इति। दण्डकस्य समग्रं राज्यम् एतादृशैः व्यवहारैः पूर्णम् अस्ति इत्यपि सः अवगतवान्। अतः सः एकं यज्ञम् आरब्धवान्। तदीयं राज्यम् एव नाशयितुं समर्थां प्रबलां शक्तिं सः आवाहितवान्। ततः सः शापं दत्तवान्, पवित्रात्मनः निर्दोषिजनपशुभ्यः च ऋते समग्रं दण्डकराज्यम् एव अग्नेः आहुतिः भवतु इति। ततः अचिरात् एव राजधान्याम् इतरनगरेषु ग्रामेषु च अग्निज्वालाः उत्पन्नाः। कानिचन दिनानि यावत् प्रवृत्ते तस्मिन् विनाशयज्ञे राजा दण्डकः, दुष्टाः तदनुयायिनः च आहूतयः जाताः। दण्डकस्य समग्रं साम्राज्यं दग्धं जातम्। प्राणैः सहिताः सज्जनाः पशुपक्षिणः च अन्यत्र गतवन्तः जीवधारणार्थम्। शताधिकक्रोशमितः भूभागः समग्रः भस्ममयः जातः। आहो, अतिघोरा विनाशलीला! दिनेषु गतेषु कालचक्रं परिवृत्तम्। वृष्टिकारणतः तत्रत्या भूमिः आर्द्रा जाता। वायुना आनीतानि बीजानि तत्र अङ्कुरितानि। शताधिकवर्षाणाम् अनन्तरं तत्र घोरम् अरण्यं निर्मितम् अभवत्। तच्च आदौ तपस्विनां ऋषिमुनीनाम् आश्रयस्थानम् आसीत्। अनन्तरकाले तत् राक्षसादीनाम् अपि आश्रयस्थानम् अभवत्। ये ऋषिमुनयः एतस्य अरण्यस्य इतिवृत्तं जानन्ति स्म, ते एतत् वनं दण्डकारण्यत्वेन निर्दिष्टवन्तः। एवं स च प्रदेशः दण्डकारण्यत्वेन प्रसिद्धम् अभवत्। अपूर्वा घटना एषा इति सन्दीपः चमेली च युगपत् उक्तवन्तौ।